शर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः आज्यस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ॐ मधुमातारताजते मधुक्षरन्दसिन्धवः माद्धेर्नः सन्तोषतीः मधुरग्नमुतोषसि मधुपत्पार्थिमगुम्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्धेर्गावो भवन्तु नः यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणाम्नाद्येन वीर्येण परमोऽन्नातो मधव्योऽसानि मधुना स्तपयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि. Hi, my name is Kalairasa Singharaja, and I'm here at Sringeri Temple celebrating Shivaratri, and I'm here to play the Mridangam. I've been playing Mridangam for 10 years now, and I'm playing the bhajans. I'm playing to around 13 songs, and the songs are mostly in Kanda Chapu and Chadusram. The celebration started at the afternoon, and it's going till midnight, 2 o'clock. And I wish all of you guys a happy Shivaratri.